ओम गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परम ब्रह्मा तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा अविघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवा वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शांति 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 हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादः महोदय। अत्र प्रथमं हर्षामहोदयायाः किञ्चित् प्रश्नः अस्ति, प्रथमं तस्य चर्चां कुर्मः वा? आम् महोदय, भवत्याः प्रश्नः किमस्ति इति वदति वा? अहं गृहकार्यं द भारत रत्न विश्वेश्वरय्या, अहं न जानामि बट हू चेक माय पेपर दिस इज आस्क योर टीचर। सो अहं प्रश्नः किम् आसीत्, भवत्याः उत्तरं किम् आसीत्? न न प्रश्न मीन्स् सी 8 to 10 सेण्टेन्स् ऐ हेव् टु रैट् डौन् फोर् विश्वेश्वर्य। सो ऐ रैट् डौन् देट् बट् see just make one sentence akarshanam, just red mark, that's it. And another where see red adya api paryatakah akarshanam asti. I am writing about the bridge. The bridge jalabandha nirman karoti like tesham. If you want, I can read the sentence. Ekam karyam karot mahode sampurna kati vakyani santi it's like a 10 sentence. Dasha vakyani patatu. Okay. Moksha gundam Vishveshwaraya janma Karnataka rajye Mysore nagare Muden halli grame चतुर्दश पञ्चादश सेप्टेम्बर् 1861 दिने आसीत्। सः निमिषः मात्रं क्षणं न व्ययः अकरोत्। सः अभियन्त्रणा अभ्यासं पुणे विश्वविद्यालयात् प्राप्तवान्। 1894 सः सक्करग्रामे जलस्य समस्यां समाधानं कृतवान्।
1904 सह पुना समीपस्थिते समीपस्थे खड़कवासला जलबंधः निर्मितवान्। जलबंधे स्वचालित द्वारान् निर्मितवान्। तत्द्वारम् अनुकृते परिकल्पना अमेरिका पनामा जलबंधः निर्मितवान्। सः विश्वविख्यात प्रसिद्धि प्राप्तवान्। 1909 सः मैसूरः दीवानः नियुक्तवान्। सः बहवः निर्माणं कार्यं कृतवान्। तेषां मध्ये कृष्णराजः सागरः जलबंधः अत्यंत प्रसिद्ध आसीत्। अद्य अपि पर्यटकाः आकर्षणम् अस्ति। अद्यापि पर्यटकानां आकर्षणम् अस्ति। पर्यटकानां अथवा बहवः पर्यटकाः तत्र गच्छन्ति एवमपि लेखितुं शक्यते। न केवलं जलबंधस्य परिकल्पना किन्तु तत सेव्यते बहवः हेतवः। सः निःशुल्कः शिक्षणं सर्वं जनाय प्रार्थयतवान्। सः किमर्थम् अस्ति हि रेकमेंड लाइक प्रार्थयतवान् रेकमेंड इट इज नॉट हैपन बट he requested that at least prarthitavan saha shikshan kshetre bahavah yogdanam krutvan 1962 saha deha tyag nij gruhat bangalore nagare asit saha janmadinah 1968 पर्यंतं राष्ट्रीय अभियंता दिवसः इति आख्यात। तत्र सः जन्मदिन तस्य जन्मदिनं किल तस्य हिज बर्थडे तस्य जन्मदिन 1968 पर्यंत राष्ट्रीय जन्मदिनम् ओके आई I have one question. Whenever in Hindi we write the year like 1962, Sane, we use Sane. In Sanskrit, what we have to use? Samvatsare. Samvatsare. Okay. Samvatsare 1968, like. संवत्सरे वर्षे अपि वक्तुं शक्यते एण्ड् हौ वी केन् से इन् संस्कृत 1968 इत्युक्ते गो फ्रोम् द लास्ट् 68 हौ विल् यु से 68 numbers we have to go back to numbers is it yeah try remembering from 60 onwards you say shashtashashtihi इत्यपि वक्तुं शक्यते अष्ट फस्ट् यु मस्ट् से 68 देन् एड् 1900 एकोविंशति दश एकविंशति इत्युक्ते किम् 21 19 is 19 we say in different
Navadasha. Ashta Ashta Vimshati Tama. We have to say Tama, right? Yeah, Tama, correct. Ashta Shashti Tama. Ashta Shashti Tama. Navashatatama. No. Navadasha Satatama. Navadasha Satatama. Navadasha Satatama. Navadasha Katham Bhavati. 19 is there. Sorry, Nava. तत्र 68 तस्य संस्कृते किं भवति अष्टषष्टि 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 षष्टि अधिक एकोनविंशति तमे वर्षे इति वक्तव्यम् एकोनविंशति तमे वर्षे तमे संवत्सरे एकोनविंशति एकोनविंशति 1900s एव एकोनविंशति सहस्र isn't it 1900s इत्युक्ते अष्टषष्टि नवशतोत्तर एकसहस्रम् तत्र शतमेव शततमे अष्टविंशत्यधिक अष्टविंशति अधिक अष्टविंशत्यधिकषष्टि अधिक एकोनविंशति शतवर्षे शततमे वर्षे एकोनविंशतितम विंशति अधिक विंशतितम अधिक वा अष्टषष्टि अधिक वी हैव ऑलरेडी सोल्ड अधिक
Once again, we will not tell that actually. Ekona vimshati shatatame tamvatsare. Astu agre pashyamah va. Punaha agrima varshe ityukte idanim January mase bhavanta sarve pariksham lekhishyanti. अग्रिम वर्षे कति जनाः अत्र कार्यं कर्तुं शक्ष्यन्ते ते वैयक्तिकरूपेण मां सूचनां प्रेषयन्तु अत्र पाठनं वा अथवा स्लाइड्स तस्य प्रिपेयरिंग स्लाइड्स अथवा होमवर्क करेक्शन तत्सर्वं कति जनाः कर्तुम् इच्छन्ति कर्तुम् शक्ष्यन्ते ते मां वैयक्तिकरूपेण सूचनां प्रेषयन्तु अस्तु हा हाँ एक वारम षष्ठी विभक्ते है पुनरावलोकनम कुर्मः पंचमी विभक्ति पर्यंतम क्लेशः नास्ति किल सम्यक जानन्ति सर्वे इति मन्ये तत्र प्रश्नाः सन्ति वा अस्तु रामस्य अकारांत पुल्लिंगः राम शब्दः रामस्य रामयोः रामाणां एकैकं वाक्यं वदन्तु अमी महोदये महोदय नास्ति महोदय नास्ति वा आसीत् सा yeah, she was here. अस्तु गायत्री महोदयायाः आरोग्यं सम्यक् नास्ति उत्साही सम्यक् वदतु महोदय रामस्य पत्नी सीता रामयोः अग्रज अनुजा अग्रजा अनुजा अनुजा मैं करेक्ट ब्रदर लिए अनुजा है और लक्ष्मण भरदा भरदा चत्रुकच्च हाँ एवं नास्ति महोदय रामस्य रामस्य पत्नी सीता तत् सम्यक् अस्ति रामयोः टू रामास आर देयर हियर ओके टू रामास ओके सो रामयोः ग्रहम आर क्लोज समीपे रामयोः ग्रहे समीपे गृहं रामयोः रामयोः ग्रहं समीपे अस्ति रामानां मेनी रामास रामानां द्विचक्रिकायाः कार्यालयं गच्छन्ति हा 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 एवं नास्ति रामाणां तत्र षष्ठी ओके नो आई एम जस्ट मिक्सिंग इट सॉरी सॉरी यस यस रामानां द्विचक्रिकाः नो आई डोंट वांट टू सी दैट रामानां ग्रहस्य ग्रहे बहवः वृक्षः
अस्ति बहवः वृक्षाः सन्ति वृक्षाः सन्ति वृक्षाः सन्ति अग्रे प्रसाद महोदय रामस्य पुत्राः लवकुशौ रामयोः रामयोः टू रामास् या टू रामास् रामयोः पुत्राणां पिककाकयोः को भेदः एवमेव ओ रामयोः बलराम श्रीरामचन्द्रयो ओ ओके ओके अथवा बलराम परशुरामयोः को भेदः बलराम परशुराम योः का भेदः राम रामयोः परशुरामयोः रावणाः योः याः सर्वेषां न सम्बन्धम् अस्ति रामाणां रामाणां that is three Ramas Balarama Parashurama Sri Rama Balarama Parashurama Sri Rama Sri Rama Sri Mana Balarama Sri Rama Parashuramasya Ramanam Ramanam परशुरामाणां बलरामा सम्बन्धः नास्ति सम्बन्धः नास्ति कालः समकालीनः अपि समकालमपि नास्ति इति वक्तुं समकालः नास्ति अग्रे हर्ष महोदय अर्जुनस्य अग्रजः युधिष्ठिरः पाण्डवानां धनञ्जयः श्रेष्ठः बालकयोः बालकयोः जननी आगच्छति हिना महोदये अहं सस्यस्य सेवनं करोमि वृक्षयोः महोदये सस्यं नपुंसकलिङ्गशब्दः अत्र पुल्लिङ्गस्य उपयोगं करणीयम् ओके छात्रः अद्य न्यायस्य हेतोः अत्र आगतवान् किमर्थम् आगतवान् अध्ययनस्य अध्ययनस्य वृक्षयोः
फलानि आनयतु देन गृहाणां मीन्स गृहाणां गृहं नपुंसकलिङ्ग शब्दः ओ सॉरी अच्छा विद्यालयं मीन्स ओके विद्यालयः देन इट विल बी विद्यालयात् विद्यालयानां विद्यालयानां पश्चात् उद्यानम् अस्ति तत्र विद्यालयानां वन् अनदर् वर्ड् विल बी देयर् सम अदर् तत्र षष्ठी न आगच्छति कार्यालयानां विल बी इट्स ओके कार्यालयानां पश्चात् उद्यानम् अस्ति उसके पीछे मीन्स इट इज बिहाइंड द उद्यानम इज बिहाइंड पृष्ठतः मीन्स ऑल कार्यालयस आर देयर बिहाइंड दैट वन गार्डन इज देयर पृष्ठतः ओके तत्रापि पंचमी आगच्छति कार्यालयेभ्यः पृष्ठतः उद्यानम् अस्ति इति अच्छा So then we can use any puraha or upari or something like puraha. Tatra shashti vibhaktiyam esham upayogam na bhavati. Achha, okay. Okay. Karyalayasya krute. Ha, janaha. Ha. Janaha. Agatvan. No. Agatavantaha. आगतवन्तः अग्रे प्रिया महोदय एव अहमस्मि प्रीति महोदय अहं सास्मि निर्मल महोदय वेलनी वेलनी महोदयः अस्ति वेलनी महोदय सर्वदा भीता अस्ति कस्य वेल्लन्या भीतिः महोदय वेल्लन्या भीतिः वेल्लन्या भीतिः अस्तु गृहे बहवः सन्ति इति मया गृहे एका वेल्लनी नास्ति बहवः वेल्लन्याम् बहवः वेल्लन्यः अस्तु ओके अहं शिक्षकस्य प्रिय छात्रं छात्रः अस्मि अहं शिक्षकयोः प्रिय छात्रः अस्मि अहं शिक्षिकाणां प्रिय छात्रम् अस्ति छात्रः अस्ति अहं छात्रः अस्मि रमेशस्य पुत्री अत्र अस्ति रमेश महेशयोः पुत्राः गृहे सन्ति शालानां कुञ्चिकाः स्यूते सन्ति श्रीकृष्णः अर्जुनस्य विषादं How do I say, got rid of Nivarayati. Shri Krishna Arjunasya Vishadam Nivarayati. Pandava Yoho. मित्र श्रीकृष्ण अस्ति पाण्डवयोः इत्युक्ते ओन्ली टू पाण्डवस् या ओके ऐ जस्ट् मेन्ट् भीमार्जुनयोः यू केन् से भीमार्जुनयोः रक्षकः श्रीकृष्णः अस्ति पाण्डवानां सेनापतिः दृष्टद्युम्न आसीत् रमेश महोदय एषा रामस्य लेखनी
बलराम कृष्णयोः को भेदः रामानां पुत्राणां विद्यालयं गच्छन्ति पुत्राणां इति नास्ति महोदय रामानां पुत्राः their sons no ramana three ramas ramanam putrah vidyalayam gachanti agre rita mahodaye ramasya syutah raktavarnah asti balakayo pathshalam दूरे अस्ति पाठशाला दूरे अस्ति रामाणां गृहं गृहे उद्यानः अस्ति गृहे एव उद्यानम् अस्ति वा अस्तु महोदय बिग हाउस विद इन द हाउस यस और गृहं परितः इज नॉट करेक्ट रामाणां गृहं परितः तत्र रामाणां रामाणां गृहं परितः उद्यानः अस्ति उद्यानम् अस्ति अस्तु अग्रे गच्छामः वा इकारान्तपुल्लिङ्गः हरिशब्दः षष्ठी विभक्त्यां पञ्चमी विभक्तिपर्यन्तं क्लेशः नास्ति किल अस्तु षष्ठी विभक्त्या हरेः हर्योः हरीणाम् गायत्री महोदय अहमस्ति ओ सुन्दरी महोदय अस्ति वा अस्ति अस्ति विलम्बेन आगतवती इति मन्ये अस्तु रामचन्द्रस्य एव न न अकारान्तपुल्लिङ्गशब्दस्य वदतु अकारान्तः कृष्णस्य जननी यशोदा बालकौ वस्त्रयोगो प्रक्षालनं कुरुतः वनदेवता कुरुत बालकयोः वस्त्राणां प्रक्षालनं ग्रामदेवता ग्रामाणां संरक्षणं करोति अस्तु इदानीं हरिशब्दः महोदय हरिशब्दः पञ्चमी विभक्ति कृपया वाक्यानि ओ एवं वा हरेः ऐ फील् डिफिकल्टि इन् दट् अस्तु गायत्री महोदये पञ्चमी विभक्त्यां वदतु प्रथमं यस् महाकाव्यं कवेः काव्यं ज्ञास्यति पुनः Maha is a girl name. Maha Kavehe Kavyam Nyasyati. Kavehe Kavyam ityukte tatra shashti bhavati kila. Kavis Kavyam. Panchami vibhakti also Kavehe only will come. Meaning when you use Panchami vibhakti, that separation of whatever He's learning from the kavi. Astu. Balike kavibhya kavyam shoshyati. Then mahilaha kavibhyaha kavyam shrutva graham agachanti. कविभ्यः काव्यं श्रुत्वा इत्युक्ते तत्र षष्ठी आगच्छति किल नो अवर्
they listen from him, them, from the poets and come home. They are not listening his, their poem. From them, they listen. Agree. अहं फलं प्राप्नोति अहं प्राप्नोमि किल प्राप्नोमि I'm sorry प्राप्नोमि हरे हे अहम फलम प्राप्नोमि हरिभ्याम अहम फलानि प्राप्नोमि हरिभ्यः अहम फलम प्राप्नोमि हर्षा महोदय अहम कवेः काव्यं प्राप्नोमि अहम कविभ्यां काव्यं प्राप स्वीकरोमि अहम कविभ्यः काव्यं स्वीकरोमि नाउ षष्ठी अग्रे षष्ठी राइट षष्ठी अनन्तरं कुर्मः पञ्चमी विभक्तिं समाप्य हीना महोदय I'll speak later after 5 minutes एवं वा निर्मल महोदय अहम् हरेः भीतः अस्मि अहं कविभ्यां कवितां प्राप्नोति प्राप्नोमि अहं कविभ्यः उपहारं प्राप्नोमि महोदय एकवचनं सेंटेंस पुनः एकवारं वदतु अहं हरेः भीतः अस्मि हाउ इज इट फ्रॉम भीतः वी यूज पंचमी विभक्ति भीतरार्थानां भय हेतुः तत्र पंचमी एव भयस्य कारणं यः भवति तस्य पंचमी भवति व्याघ्रात् भीतिः अस्ति किल व्याघ्रः इति अकारान्त शब्दः वी डिड वन फुल एक्सरसाइज ऑन दिस नो फुल होमवर्क वाज देयर ऑन दैट अत्र इकारान्त पुल्लिङ्गः हरेः भीतः सम्यक् एव अग्रे कवेः पत्रम् आनयतु मुनिभ्यां प्रसादम् आनयतु मुनिभ्यः फलानि स्वीकरोतु स्वीकरोतु न आगच्छति खलु मुनिभ्यः फलानि स्वीकरोतु स्वीकरोमि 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 स्वीकरोतु इस आल्सो राइट नो तदपि साधु एव प्रिया महोदय शिष्यः मुनेः ज्ञानं स्वीकृतवान् शिष्यः मुनिभ्यां
ज्ञानं स्वीकृतवान् शिष्यः मुनिभ्यः ज्ञानं स्वीकृतवान् रमेश महोदय अहं हरेः पुस्तकं स्वीकरोमि अहं हरिभ्यां पुस्तकानि पुस्तके स्वीकरोमि अहं हरिभ्यः पुस्तकानि स्वीकरोमि ऋता महोदय महोदय कैन वी यूज तः हियर हाउ कथम तत्र हरेतः इति हरितः हरितः एव भवति हरितः कैन वी यूज टू कंटीन्यूअस वर्ड इन पंचमी हरितः हस्तात कैन वी यूज हां हरितः हस्तात अथवा हरेः हस्तात् एव किमर्थं रः तत्र देव आई वाज हैविंग सम कंफ्यूजन वेदर वी कैन यूज हरेतः अथवा हरितः हरि हरितः हरि या इट इज द प्रातिपदिका राइट यू हैव टू यूज प्रातिपदिका फॉर तः हरेः हस्तात् तथा वक्तुं शक्यते हरेः हस्तात् वस्त्रं पतति हरिभ्याम् अहं हरिभ्याम् पुरस्कारं स्वीकरोमि ते हरिभ्यः भीताः सन्ति धन्यवादः महोदय अध्ययनं कुर्वन्ति तथापि वक्तुं शक्यते ते हरिभ्यः अध्ययनं कुर्वन्ति अग्निः अस्ति हरेः रविः कवि सर्वे उक्तवन्तः अग्निः अस्ति तदनन्तरं इकारान्ते कपिः पाणिः अग्निः यतिः महोदय यतिः इत्युक्ते किम् यतिः इत्युक्ते संन्यासी एव ओ धन्यवादः महोदय वारि वारि इज आल्सो लाइक हरि वारि नपुंसकलिङ्गशब्दः वारि वारिणि वारिणि इति रूपाणि जलम् जलमपि नपुंस जलं जल जलं जले जल शलेटल् भक्ताः हरेः आशीर्वादं स्वीकुर्वन्ति हरेः आशीर्वादं प्राप्नुवन्ति भक्ताः हरिभ्याम् आशीर्वादं स्वीकुर्वन्ति जनाः हरिभ्यः आरोग्यं प्राप्नुवन्ति अग्रे षष्ठी विभक्त्यां कुर्मः वा गायत्री महोदय हरेः पत्नी लक्ष्मी अहम् एतौ कवयोः कविताम् इच्छामि सा एते कवीनां कविता गायति कवितां गायति हरप्रसादः हरेः हस्ते
सुदर्शन चक्रम अस्ति हर यो हो हर यो हो तू हरिस या हर यो हो अश्व आरोहणम हरियो अश्व धाव वेगेन धावन्ति इति वक्तुं शक्यते धावतः हरियोः अश्वोः अश्वौ वेगः धावतः अश्वौ अश्वौ या अश्वौ वेगतः धावतः वेगेन वेगेन धावतः हरीनाम दैट इज थ्री हरीस हरीनाम हरीनाम चलनचित्रम गच्छन्ति चलनचित्रम पश्यामि पश्यामि या अग्रे हिना महोदय रवे रवे हे आकाशे प्रकाशयति रवि ही आकाशे प्रकाश नो बट आई हैव टू यूज रवे राइट सो दिस सेंटेंस इज नॉट राइट तत्र रवेः आकाशे रवेः किरणा अस्ति आकाशे रवेः रवे किरणा किरणम् अस्ति किरणः वा किरणं वा किरणम् किरणा किरणम् इत्युक्ते तदा किरणानि किरणानि ओके सो आई हैव टू यूज किरणानि नो इट इज नॉट अ सिंगल रे नो या इट्स नॉट अ सिंगल रे राइट बहुव आकाशे रवे हे किरणानि प्रसरन्ति प्रसरन्ति स्प्रेड्स या आकाशे रवेः किरणानि प्रसरन्ति किरणः पुल्लिङ्गः किरणः इत्युक्ते किरणा किरणा ओके रवयोः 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 अश्वोः वेगेन धावतः अश्वौ रवयोः अश्वो वेगेन धावतः रवीनाम एकम नामः भानवः नामः इति नास्ति नाम रवीनाम एक नाम भानवः पुनरेकवारम रवीनाम एकम नाम भानवः अस्तु अग्रे किं महोदय महोदय रवीनां बहुवचनं या सो मेनी सन्स नेम इज वन व्हाट इज द सेंटेंस रवीनां एकं नाम
भानवः रवीनाम ओ एवं वा तत् सम्यक् नास्ति महोदय अन्य वाक्यं वदतु ओ सम्यक् नास्ति महोदय कवीनां वदतु कवीनां instead of Ravina, it's very difficult with many sons. So, Kavinam. Kavinam, Ekam Nama. Kapi. Kapi. Kapinam. Kapinam. Ekaha. Hanumanaha. Ah, Tatra Panchami Agachati Kila. Among among Vanaras. Oh. He is special, someone special. Kapinam. Kapinam Hanuman. Kapinam Hanuman. Kapinam Hanumanaha Srishtha. Tatra Kapinam Samuha Asti. Eva Mapi Vaktam Shakyam. Kapinam Samuha Asti. सुलभतया वक्तुं शक्यते असुलभतया इज इट अस्ति या संति समूहः अस्ति ओ समूहः अस्ति सो दिस वन इज आल्सो राइट नो मैडम कपिनाम हनुमान श्रेष्ठ अस्ति हां श्रेष्ठः हां ओके भक्तः एंड नाउ माय टर्न नो भक्तः हरे हे सदा स्मरति भक्तः हरे हे हरे हे नाम सदा सदा स्मरति सदा स्मरति सः कवयोः काव्यान् श्रुतवान् काव्यानि श्रुतवान् हरिणां नामानि सहस्र सन्ति अग्रे निर्मल महोदय वा हरेः पुत्र संस्कृतं पठति कवयोः कविताः सम्यक् सम्यक् सन्ति ऋषीणां श्लोकान् सम्यक् सन्ति ऋषीणां श्लोकान् श्लोकाः श्लोकाः ओके ओके सॉरी श्लोकाः ऋषीणां श्लोकाः सम्यक् सन्ति मुनेः माता देवालये अस्ति कवयोः कव्योः काव्यानि लघुपुस्तके सन्ति कपीनां शिशवः वृक्षे सन्ति कवेः सृष्टिः रामायणं Is that right, Mahadi? Sammyakva? Aham Kaveho... Tatra Valmiki api vaktam shakyate. Valmiki hi iti... Valmikehe... Valmikehe srishtihi Ramayanam. Aham Kavayoho mitram asmi.
कवीनाम रुचिः भिन्नम् आसीत् रमेश महोदय सः हरेः पुत्रः हरियोः सर्वान् रक्षति कवीनां कालिदासः कविता सरलः तत्र हरियोः तदेकवारं वदतु महोदय हरियोः सर्वान् रक्षति रक्षतः रक्षतः महोदय बट दैट सेंटेंस ओनली इज रॉन्ग आई थिंक किमर्थम how mahoji you're not talking about the sentence mahoday punar ek varam vadatu hariyoho sarvan rakshatah tatra ha mahoday हरयः सर्वान् सर्वान् रक्षतः इति सम्यक् भवति किन्तु हर्योः इत्यत्र षष्ठी विभक्ति किल हरयः हर हर्योः इति वक्तुं शक्यते हर इस् ईश्वर हरि इस् विष्णु हर हर्योः हर हर्योः अन्तरं न श्रूयते महोदय सम्यक् न श्रूयते हर हर्योः सर्वान् रक्षतः न न महोदय तत्र यु आर् शोयिङ्ग् पोसेशन् वेन् यु आर् यूसिङ्ग् षष्ठी विभक्ति इट् बिलाङ्ग्स् टु सम्बडि ओके सो यु केनाट् से दे सेव् एव्रिबडि वेन् यु आर् सेङ्ग् दे सेव् एव्रिबडि यु केनाट् यूस् षष्ठी हर्योः हर हर्योः कः भेदः एवं वक्तुं शक्यते हरियोः एक्ट् सेव्ड् एव्रिबडि हरियोः एक्ट् तथा वक्तुं शक्यते हर हर्योः कृत्य कृत्य सर्वे रक्षणं कृत् कार्येण अवतारं सर्वे रक्षिताः सर्वे हर हर्योः कारणेन सर्वे रक्षिताः बिकॉज ऑफ देम ऑल आर सेव्ड तथा वक्तुं शक्यते अवगतम् यू रिपीट मैडम हर हर्योः दिस हर इज ईश्वर हरि इज विष्णु हर हर्योः कारणेन बिकॉज ऑफ देम सर्वे रक्षिताः एवरीबडी इज सेव्ड ओके महोदय अग्रे वदतु बहुवचनम् कवीनां कालिदासः कविता सरलः कवीनां अमाङ्ग् द कवीस् तत्र कालिदासस्य कविता सरला अस्ति कालिदासस्य कविता युद्धकाले हरेः शङ्खघोषः कौरवान् भीतम् अकरोत् कौरवान् भाययति इत्यपि वक्तुं शक्यते भाययति भाययति
भीतम अकरोत इज नॉट रॉन्ग भीतिम अकरोत भीतिम जन जनयति अजनयत भीतिम भीतिम नॉट भीतम भीतिम अजनयति गौरवान भीतान अकरोत एवं वक्तुं शक्यते भीतान अकरोत तो हर युद्ध काले हरे शंख घोष कौरवान भीता तत्र कौर द्वितीय बहुवचन कौरवान भीता भीताम अकरोत भीतिम अकरोत भीतान भीतान अकरोत भीतान अकरोत हर्योह लक्ष्य संधानम सम्यक स्तः मुनीनाम शिष्याः अध्ययनं कृत्वा गृहं आगतवन्तः अग्रे बरी महोदय हरेहि अग्रजः बलरामः हरिपोः युतके हरितवर्णः हरीणां श्रीकृष्णः श्रेष्ठः तत्र वेन् यू आर् सेयिङ्ग् हरीणां श्रीकृष्णः श्रेष्ठः शुड् इट् नाट् बि पञ्चमी वृक्षाणां नारिकेलः श्रेष्ठः दीस् आर् द एक्साम्पल्स् अस्तु ऐ जस्ट् वाण्टेड् टु चेक् भक्तानां भक्ताः हरीणां रक्षणं प्राप्नुवन्ति वट् इस् दि फस्ट् सेण्टेन्स् इस् सेट् फार् एकवचन हरेः अग्रजः बलराम इस् दट् करेक्ट् आम् महोदय हरेः एल्डर् ब्रदर् Now, we are talking about Shashti, right? So Shashti, no? Harishya. Means Harishya means Krishnasya. No. Like Ramasya. Ramasya Mantri Sumantaha Evam. Harehe Agrajaha Balarama. That's Samyak Eva. Yeah, but we are talking about Shashti. In Harehe means in Hare. No. It will be Saptami. That is Saptami. Okay. अत्र बहुवचने सुन्दरी महोदये अन्यवाक्यं वद तत् सम्यक् नास्ति ओके हरि ऐ सेड् भक्ताः हरीणाम् अनुग्रहं प्राप्नुवन्ति दट्स् ओके अग्रे अग्रे गच्छामः वा उकारान्तः गुरुशब्दः प्राप्नुवन्ति महोदय प्राप्नुवन्ति एव अत्र षष्ठी विभक्तिः गायत्री महोदये गुरोः उपदेशं शृणोतु गुरोः
Again, I don't want to say the Upadesham. Okay. What is the letter for follow? Anu. Anu. Anugachati. Anusarati. Anusarati. Guravoh Upadesham Anucharati. Guru Nam Upadesham Guru Nam Upadesham Anucharati. Anucharati. Agree. Hara Prasad Mahoday. Guru Ha Agnyam Shishyaha. Shishyaha Palayati. Anukaroti. Palayati. Palayati. Agnya, you are saying. Order. Agnya, correct. Agnya palayati. Guruho agnya. Shishyaha palayati. Guruho. Upadesham. Chatravan Chatraha Chatrav Chatrav Sunvanti Shrunutaha Chatrav you are saying yeah Shrunutaha Shrunutaha Guru Nam Guru Nam Seva Chatran Chatraha Chatraha Kuru Kurvanti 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 Agree. Hina Mahodeva Harsha Mahodeva Guru Sodenu Dhenuna Bhanuhu Shambhuhu. Okay. Sambhoho. Parvati Patihi. Shambhoho Patni Parvati. Oh, Shambhoho Patni Parvati. Shambhoho. Shambhoho. Putra Ganapati Kartikeya cha. Shambhoho. Putrau. Putro. Shambhoho putro Ganapati Kartikeya cha. Kartikeya cha. Sambhonam Bhakta janaha Sarve asti. Sarve Shambhonam Bhaktaha Santi. Santi. Sarve. Atah Sarve. Shambhonam Bhaktaha Santi. Atra Vishnuhu asti Ukarantaha Tadanantaram Vayuhu Kratuhu. Kratuhu ityukte Yajnam. Ripuhu Shatruhu. Setuhu Bandhuhu. Etat Sarvam Ukaranta Shabdaha. Pullinga Shabdaha. Rahuhu Ketuhu. Panguhu, the one who has limbs, no, one limb. Pangum langayate giri. Agree. Hina Mahode. Etasya guruho shishyaha chaturaha santu. Chaturaha asti.
शिष्या न शिष्याः चतुराः शिष्याः सन्ति गुरुवोः आश्रमः वृंदावने अस्ति गुरुणां शिष्या शिष्याः अपि तत्र आगमिष्यति गमिष्यन्ति अग्रे निर्मल महोदय गुरुः आज्ञाः पालयतु आज्ञां पालयतु आज्ञां आज्ञां पालयतु गुरुः आज्ञां आज्ञां पालयतु गुरुः उपदेशः सम्यक् अस्ति गुरुणां चरणः स्पर्शामि चरणस्पर्शाम् हां हां गुरुणां च चरणस्पर्शं गुरुणां चरणस्पर्शं करोमि करोमि तद् तदपि सम्यक् अग्रे गुरोः छात्राः विद्यालये सन्ति गुरोः वाक्यानि सावधानेन शृणोतु गुरुणां कक्षाः वृक्षस्य अधः सन्ति वृक्षाणाम् अधः सन्ति वृक्षस्य अधः मेनि गुरुस् मेनि अस्तु वृक्षाणाम् अधः सन्ति प्रिया महोदय विष्णोः सहस्रनामम् अहं न जानामि सहस्रनामानि अहं न जानामि सहस्रनामानि थौसण्ड् नेम्स् ऐ डोण्ट् नो ओके विष्णोः सहस्रनामानि अहं न जानामि किमर्थम् विष्णवोः कार्यानं समीपे अस्ति विष्णुना मित्राणि एकत्र क्रीडाङ्गणे गच्छन्ति क्रीडन्ति एकत्र क्रीडन्ति एकत्र क्रीडन्ति रमेश महोदय गुरोः पुत्रः कुन्तः गुरोः पुत्रः पण्डितपुत्रः शुण्ठः एवं गुरोः पुत्रः अपि शुण्ठः अस्तु गुरोः पादौ अनुसरामि गुरूणाम् आदरणीयम् पुनः वदतु गुरूणाम् आदरणीयम् गुरूणाम् आदरम् आदरणं करणीयम् एवं गुरु अग्रे महोदय रमेश महोदयस्य प्रथमवाक्य अर्थः कः पण्डितपुत्रः शुण्ठः इति एकं वाक्यम् अस्ति usually panditas who are panditas their children they don't know the value of that knowledge and they don't learn from their fathers so there is a saying that pandita putrah shunthah he will be stupid fellow shunthah no, is stupid ignorant shunthah रमेश महोदय उक्तवान् गुरोः पुत्रः शुण्ठः इति इट्स् नाट् अ रूल् बट् मेनी टैम्स् इट् हेपन्स् वेन् देर् इस् सो मच् आफ् नालेज् ट्रेषर् हौस् इस् देर् इन् द हौस् द चिल्ड्रन् आफ् द फेमिली दे मे नाट् अण्डर्स्टाण्ड् द
depth value of it. Yes. The term is very lightly, and they don't bother to learn whatever the knowledge is there in the house, in the father. So, Guru, what is spelling of that? What? Shunta. What is spelling of putra? Sutvan, what is? We didn't get it. Shunta. Shuntaha ityukte murkhaha iti. Can you spell it? Shankara shakaram asti kila. Shu. Then nakaram with halantam. Shun. Then ta tha mahaprana thakar. Shuntaha. Okay. Shuntaha. Okay. So it will be shru and ana half will be ana, no? No. What? It's a na, half na. Ta tha da dha na. That na you will not write. Ana. Only shuntha. Okay. Shuntha. Ta tha da dha na. Ana. It's fourth letter, no? Yeah. Fifth letter. No. Datha, datha, no. Fifth. It is not written fully. Agree. Adantana. Sundari Mahoday. Mahoday, Mama. Mahasmi. Okay. Rita Mahoday, Vadatu. Let her say Mahoday. I will come later. Or shall I? Tell. Parashuhu api Ukaranta Pullinga. Parashu. Parashuhu, Tantuhu, Venuhu, Sadhuhu. Aham Guru Aham Sadhoh Sanidhye Jnanam Prapta Vati. Jnanam Karomi. Sanidhye Jnanam Karomi. Okay. Yuvam Ripoha Shivire Ma Gachatam. Vayam Gurunam Samipe Tisthamaha. Tatra Ripoho Punarekavaram Vadatu. Yuvam. I have taken Dvivachana here. Ripoha Shivire. Ma gachatam. Don't go there. Samyakeva. Then vayam gurunam samipe tisthama. It's a gachatha because you am. No. Tatra gachatu lot lakara. Ataha gachatam samyakeva. Agre. Agre Sundari Mahogai. Mama Guruho Ashrama Amrutapuri Nakare Asti. Ragadvesho Janau Ripoho. Ragadvesho Ripoho Astaha. Jananam ragadveshau. Jananam ragadveshau. Ripoho. No. Namahoday. Samyak nasti. Because you have to use dvivachanam in shashti vibhakti. Okay. Guruho Ashirvadam Svikaromi. Guru Purnima Dine. Guru Nam
वयम पूजां कुर्वन्ति कुर्मः वयम कुर्मः वयम कुर्मः अग्रे गच्छामः वा आकारांत स्त्रीलिंगः सीता शब्दः षष्ठी विभक्तिः गायत्री महोदय सीतया पुत्रः सीतया पुत्रौ लवकुचौ सीतायाः सीतायाः पुत्रौ लवकुचौ सीतयोः सीतयोः विवाहम् टू राइट टू सीतास ओके नो आई डोंट वांट विवाहम् सीत आई कैन से सम अदर लेटर ओके शारदा गीतयोः विवाहं एकदिने अस्ति एकदिने अस्ति एकस्मिन्नेव दिने एकस्मिन् दिने अस्ति many सीतास अदरवाइज यूज बालिका शाला माला भिक्षा बालिकानां जननी ग्रामं गच्छति बालिकानां जननी ग्रामं गच्छति अग्रे सीतायाः जनकः जनकः सीतयोः तत्र देवता गुहा छाया क्रीडा एतत् सर्वं आकारान्त स्त्रीलिङ्गशब्दाः एव गुहा हिमालयस्य गुहयोः निर्जनः अस्ति गुहयोः समीपे न इन् या गुहयोः समीपे निर्जनाः सन्ति कोऽपि न सन्ति इति वक्तुं शक्यते भाषा भाषा इज आल्सो स्त्रीलिंग कैन यूज दैट आल्सो या भाषानां भाषानां संबंधः वाक्यः भाषाणां जननी भाषाणां जननी संस्कृतभाषा संस्कृतभाषा
अग्रे हर्षा महोदय लतायाः पुष्पं सुंदर अस्ति लतयोः पुष्पं सुंदरम अस्ति लतानां पुष्पाणि सुंदरम माला कुंभति पुनरेकवारं लतानां पुष्पाणि मालां गुंफति मेबि ओके अहम् लतानां पुष्पाणि मालां गुंफामि पुष्पेभ्यः किल विद् फ्लावर्स् राइट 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 अहम् लतानां पुष्पेभ्यः मालां गुंफामि अग्रे हिना महोदय एतस्य लतायाः पुष्पाणि सुन्दराः सन्ति पुष्पाणि सुन्दराणि पुष्पाणि सुन्दराणि अच्छा पुष्पा सो वी हैव टू एडजेक्टिव पुष्पा इज सुंदर या सुंदराणि सन्ति सख्योः बालकाः उद्याने क्रीडन्ति या जन सख्योः अस्तु अस्तु अग्रे तत्र सखी इति रसना इत्युक्ते किं नालिके स्त्रीलिङ्गे रसना नासिका विद्या चिन्ता प्रजा गङ्गा गङ्गायाः जलं पवित्रम् अस्ति गङ्गा यमुनयो गङ्गायाः नो गङ्गा यमुनयोः मेलनं कुत्र भवति गङ्गायोः तु देन् इट् विल् बि टु गङ्गास् नो सि गङ्ग तत्र गङ्गयोः इति वक्तुं शक्यते अथवा गङ्गा यमुना बोत् आर् आकारान्तस्त्रीलिङ्गानि गङ्गा यमुनयोः मेलनं कुत्र भवति ऐ विल् स्पीक् अनदर् थिङ्ग् शालयोः छात्राः नाट्यगृहे आगतवन्तः आगतवन्तः सम्यक् ओके विद्या आल्सो नो विद्या नाम No, I will make it and I'll tell you. अस्तु इदानीं समयः अभवत् अग्रिमकक्ष्यायाम् अग्रे पठामः So it will be now ikarant
ना ना आकारांत स्त्रीलिंगे अन्य छात्राः अपि सन्ति किल अग्रिम कक्षायां ते वदन्ति तदनन्तरं ईकारांत स्त्रीलिंगः एवं कुर्मः तदनन्तरं सर्वनामशब्दाः छात्राः सन्ति महोदय भीताः छात्राः सन्ति भीताः छात्राः वेलनी तो अस्ति एव हां वेलनी अस्ति भार्या भार्या वेलन्या भीता अस्मि भार्या एव वेलन्या भीता अस्ति वा सम्यक् वी वुड लाइक टू मीट हर वयं सर्वे भवतः गृहं आगच्छामि वेलन्या सह वेलन्या अस्माकमपि वेलन्या स्वागतम् वेलन्या वेलनी गृहात् बहिर् न नेतव्यं वा वी विल डोनेट गृहे गृहे एकं वेलन्या मात्र अस्ति वयं शतं वेलनी ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 हरिः धन्यवादः महोदय।